भारतीय दर्शन वर्गे अद्वैत वेदांतानुसारम् अध्यास लक्षण विचारः अस्मिन् विषये अस्माकम् आलोचनं प्रवर्तते। 47,300 संख्याकः यः अंशः भारतीयदर्शनमिति तत्र द्वितीये पुस्तके 13 पाठः भवति अयम् अध्यासलक्षणविचारः इति। एषा कक्ष्या उच्चतरमाध्यमिककक्षा भवति। तर्हि इदानीं वयं पठामः। इदानीं पूर्ववर्गेषु ब्रह्मलक्षणविषये अस्माकम् आलोचनमासीत्। अस्माकम् आलोचनम् अभवत् मायायाः स्वरूपविषये। परन्तु अद्वैत वेदान्ते ब्रह्म मायां च व्यतिरिच्य अपरे अपि बहवः विषयाः सन्ति ये बहु गुरुत्वपूर्णाः सन्ति। येषाम् आलोचनं विना अद्वैत वेदांत शास्त्रं न अग्रे सरति। तेषु अध्यासः तथैव एकः विषयः भवति। ब्रह्म कथं जीवः ब्रह्मणः कथं जीवत्वं, कथं ब्रह्मणः जगतः समुत्पत्तिः इत्यादि बहूनां प्रश्नानाम् उत्तरमेव दातुं न शक्यते यदि अध्यासस्य आलोचना न सम्भवति। अतः प्रियछात्राः, अस्मिन् आलोचनसत्रे वयं पश्यामः अध्यासस्वरूपविषये किम् आलोचनम्। अस्मिन् वर्गे वयं किं ज्ञास्यामः? अस्मिन् वर्गे अध्यासालोचनस्य प्रयोजनं, किमर्थम् अध्यासस्य आलोचनम् अपेक्षते, अस्मिन् विषये आलोचनं भविष्यति। ततः आलोचनं भविष्यति अध्यासपदस्य अर्थविषये, ततः अध्यासलक्षणविषये, किञ्च लक्षणस्थपदानां विचारः ततः भविष्यति, ततः अध्यासस्य भेदानाम् आलोचनं भविष्यति, ततः अध्यासः अस्ति अत्र किं प्रमाणम् इति वयम् आलोचयामः। ततः सर्वेपि लौकिकाः शास्त्रीयाश्च व्यवहाराः आध्यासिकाः एव, अध्यासपूर्वकम् एव सर्वे व्यवहाराः प्रवर्तन्ते इति वयम् अस्मिन् आलोचने प्राप्स्यामः। तर्हि अध्यासालोचनस्य किं तावत् प्रयोजनम् इति आदौ आलोचयामः। अद्वैतवेदान्तस्य कः विषयः? कः विषयः अद्वैतवेदान्ते प्रतिपाद्यते इति चेत् जीवब्रह्मैक्यं, जीवब्रह्मणोः ऐक्यम् अद्वैतवेदान्ते प्रतिपाद्यते। इदानीं जीवब्रह्मणोः ऐक्यं यदि लोकतः एव प्रसिद्धं, यदि सर्वे एव जानन्ति यत् जीवः ब्रह्म उभयम् एकमेव, तर्हि आलोचनस्य प्रस्तावः निरर्थकः। परन्तु तथा न भवति। वयं जानीमहे जीवः अल्पज्ञः भवति, परिच्छिन्नः भवति, ब्रह्म सर्वव्यापी भवति, एकमेव नित्यं तत्त्वं भवति। अतः जीवब्रह्मणोः कश्चित् भेदः लोके प्रसिद्धः। इदानीम् अयं भेदः यदि तात्विकः नाम अयं भेदः यदि नित्यः, तर्हि अस्य भेदस्य अपाकरणं कर्तुं नैव शक्यते। कदाचिदपि जीवब्रह्मणोः ऐक्यं तदा न सम्भवति। तर्हि आदौ इदं प्रतिपादनीयं यत् जीवब्रह्मणोः योऽयं भेदः, सः भेदः सत्यभूतः नास्ति। अर्थात् जीवब्रह्मणोः भेदः मूलतः नास्ति इति आदौ प्रतिपादनीयम्। अतः एव अध्यासस्य आवश्यकता वर्तते। यतः शुद्धब्रह्मणः देह इन्द्रिय मनोबुद्ध्यादिषु अध्यासः
प्रतिपाद्यते तेनैव तस्य जीवत्वं सम्भवति। अंतःकरणे चैतन्यस्य अध्यासे सत्येव जीवत्वं सम्भवति। अतः इदं जीवत्वम् आध्यासिकम् इति आदौ प्रतिपादनीयम्। अयं भेदः भ्रमभूतः इति आदौ प्रतिपादनीयः, अन्यथा जीवब्रह्मणोः ऐक्यं कथञ्चिदपि न सम्भवति। अतः अद्वैतवेदान्तस्य यः विषयः जीवब्रह्मैक्यं तस्य सिद्धये आदौ एव अध्यासस्य आलोचनम् अपेक्षते। किंच अद्वैतवेदान्तस्य किं तावत् प्रयोजनं? प्रयोजनं हि मोक्षः। स च मोक्षः नाम आत्यन्तिक दुःख निवृत्ति, बन्ध निवृत्ति, किंच स्वस्वरूपानुभवः। इदानीम् अयं यः कर्तृत्व भोक्तृत्वादयः बन्धाः, ते बन्धाः यदि सत्यभूताः तर्हि तेषां नाशः कथञ्चिदपि न सम्भवति। अतः अद्वैत वेदांत आलोचनस्य आदावेव यथा जनानां प्रवृत्तिः स्यादस्मिन् शास्त्रे, अतः आदौ एव वक्तव्यं यत् एते बन्धाः आध्यासिकाः मिथ्याभूताः, न हि शुद्ध ब्रह्मणि कर्तृत्वं भोक्तृत्वं वा अस्ति। शुद्ध ब्रह्मणि कर्तृत्वस्य भोक्तृत्वस्य आरोपः भवति, यतः एते बन्धाः मिथ्याभूताः, अतः एतेषां निवृत्तिः अपि सुतरां भविष्यति। एवं श्रुतिः अस्ति, तरति शोकम् आत्मवित्। अत्र शोकपदेन बन्धस्य उल्लेखः विहितः। एवं शोककारणानां सर्वेषां बन्धानां नाशः सुतरां भविष्यति। न ते बन्धाः नित्याः अपितु आध्यासिकाः इति प्रतिपादनीयम्। अतः यदिदं प्रयोजनस्य सिद्धये अपि अध्यासस्य आलोचनम् अपेक्षते। अतः वयं दृष्टवन्तः यत् अध्यासस्य आलोचनम् आदावेव विधेयं, येन अद्वैतवेदान्तस्य विषयः किञ्च प्रयोजनं सिद्ध्येत्। इतोपि अपराणि अपि प्रयोजनानि सन्ति। यथा पश्यामः, एकस्मिन् विषये अस्माकं विचारः कदा भवति? यदा तस्मिन् विषये अस्माकं सन्देहः अस्ति तदा भवति। अथवा न किञ्च यः विषयः अस्माकं किमपि प्रयोजनं साधयति तत्रैव अस्माकं प्रवृत्तिः भवति। अतः वाचस्पतिमिश्रेण भामती टीकायाम् आदावेव उच्यते, अथ यद् असन्दिग्धम् अप्रयोजनं न तत् प्रेक्षावत् प्रतिपित्सा गोचरः, यथा समनस्केन्द्रिय सन्निकृष्टः स्फीतालोकमध्यवर्ती घटः करटदन्ता वा तथा चेदं ब्रह्म इति व्यापकविरुद्धोपलब्धिः। एवं यत्र सन्देहः अस्ति, किञ्च यत् किञ्चित् प्रयोजनं साधयति तत्र एव विचारः प्रवर्तते। इदानीं यदि मम चक्षुषोः पुरतः एकः घटः तिष्ठेत्, आलोकः वर्तते, अयं घटः इति मया ज्ञायते, तदा तस्मिन् विचारः न भवति। किञ्च काकस्य कतिवा दन्ताः, अस्मिन् विषये कस्यचित् विचारः नास्ति, यतः तत् किमपि प्रयोजनं न साधयति। इदानीं यदि ब्रह्मविचारः आवश्यकः तर्हि ब्रह्मविषये ब्रह्मविचारे सन्देहः अस्ति, किञ्च ब्रह्मविचारः किमपि प्रयोजनं साधयति इति वक्तव्यं। परन्तु अत्र पूर्वपक्षिणः कथयन्ति, नास्ति, ब्रह्मविचारस्य आवश्यकता एव नास्ति। कुतः? यतः लोके ब्रह्म अत्यन्तं प्रसिद्धं। कथं प्रसिद्धं? सर्वेव अहम् इति ज्ञाने आत्मानमेव जानाति। अहं करोमि, अहं खादामि, अतः सर्वेव आत्मानं जानन्ति। अतः आत्मविषये न हि कश्चित् सन्देहः अस्ति, अतः आत्मविषये विचारः न करणीयः। किञ्च एतादृशे आत्मज्ञाने सत्यपि कस्यापि दुःखनाशः न दृश्यते। अतः आत्मज्ञाने सत्यपि दुःखस्य सत्वात्, दुःखनाशस्य अभावात् ब्रह्मविचारः निष्प्रयोजनः इत्येव सिद्ध्यति।
अतः अतः ब्रह्मविचारस्य आवश्यकता एव नास्ति। इदानीं ब्रह्मविचारस्य आवश्यकता सिद्धये अध्यासस्य आलोचनम् अपेक्षितं। कथम्? इदानीं लोके न हि शुद्धं ब्रह्म ज्ञायते। लोके देहे इन्द्रियेषु मनसि बुद्धौ च अध्यस्ततया ब्रह्मणः ज्ञानं भवति। नाम देहेन्द्रियादिभिः अभेदेन ब्रह्मणः ज्ञानं भवति। अतः कश्चित् कथयति अहं गौरः, कश्चित् कथयति अहं काणः, कश्चित् कथयति अहं संदिग्धे, कश्चित् कथयति अहं निश्चिनोमि। एतत् सर्वम् अध्यासपुरस्सरम् एव व्यवहारः। एतदखिलं तथैव व्यवहारः भवति। अतः शुद्ध ब्रह्म विषये एतेषां प्राकृतजनानां ज्ञानं नास्ति। अतः ब्रह्म आपाततः ज्ञातं, परन्तु सम्यग् रूपेण न ज्ञातं। ब्रह्मणः यत् स्वरूपं नित्यशुद्धबुद्धमुक्तस्वभावः स स्वभावः न ज्ञातः। अतः ब्रह्मविषये सन्देहः सुतरां वर्तते। किञ्च नित्यशुद्ध बुद्धमुक्तस्वभावस्य ब्रह्मणः ज्ञानात् शुकादीनां मोक्षः जातः इति श्रुतिप्रसिद्धः। अतः एतादृश ब्रह्मज्ञानात् मोक्षो भविष्यति इति श्रुतिसिद्धम्। अतः ब्रह्मविचारे सन्देहः अस्ति, किञ्च ब्रह्मणः विषये जनानां सन्देहः अस्ति, किञ्च ब्रह्मणः विचारः किञ्चित् प्रयोजनं सुतरां साधयति। अतः अध्यासस्य आलोचनम् अपेक्षते। यतः अध्यासस्य आलोचनेन एव तादृश संदिग्धत्वं किञ्चित् सप्रयोजनत्वं प्रतिपादयितुं शक्यते। तृतीयं प्रयोजनं तावत् भवति उपनिषद् वाक्यानाम् आपातविरोधदूरीकरणाय। तच्च कथं विरोधः आगच्छति? इदानीं ब्रह्मणः विषये श्रुतिषु विधिमुखेन निषेधमुखेन च उपदेशः अस्ति। इदानीं यदा निषेधमुखेन उपदेशः भवति तदा उच्यते नेह नानास्ति किञ्चन। नाम अत्र नाना किमपि नास्ति, एकं ब्रह्म एव अस्ति। विधिमुखेन तत्रैव उपदेशः भवति यत् सर्वं खलु इदं ब्रह्म इति। यदि नाना नास्ति तर्हि कथं सर्वम् आगतम् इति प्रश्नः विद्यार्थिनां मनः सुतरां दुनोति। अत्र उच्यते यत् इदानीम् अत्र पुनः एतद् वक्तव्यं यत् यदि श्रुतिवाक्यानां मिथः विरोधः स्यात् तर्हि श्रुतेः अप्रामाण्यप्रसक्तिः, श्रुतिः प्रमाणं नास्ति इत्येव समेषां मनसि आगच्छेत्। इदानीं श्रुतिः यदि प्रमाणभूता नास्ति तर्हि श्रुतिम् आधारीकृत्य इदं यद् वेदान्तदर्शनं तदपि अप्रमाणं प्रमाणहीनम् इत्येव आगच्छति। अतः आदौ उपनिषद्वाक्यानां नास्ति मिथो विरोधः इति प्रतिपादनीयम्। अतः उच्यते नेह नानास्ति किञ्चन। अत्र सत्यं नानात्वं पारमार्थिकदृष्ट्या नास्ति नानात्वम् इति प्रतिपादितं, परन्तु ब्रह्मणि जगदध्यस्तं, जगतः अध्यासः ब्रह्मणि भवति। अतः जगति यत् नानात्वं तद् आध्यासिकं, तत् पारमार्थिकं नास्ति। अतः नेह नानास्ति किञ्चन अत्र पारमार्थिकम् एकत्वं, पारमार्थिकः नानात्वाभावः उच्यते। सर्वं खलु इदं ब्रह्म, अत्र यत् प्रतिपाद्यमानं नानात्वं तद् आध्यासिकं भ्रमभूतं वस्तुगत्या नास्ति इति उभयोः श्रुत्योः नास्ति विरोधः इति सिद्धः भवति। अतः अध्यासद्वारा एव तेषाम् उपनिषद्वाक्यानां यः विरोधः सः अपाकर्तुं शक्यते। किञ्च अध्यासालोचनस्य अपरमपि प्रयोजनं वयं कथयितुं शक्नुमः यत् शङ्कराचार्येण उच्यते अध्यारोपापवादाभ्यां निष्प्रपञ्चं प्रपञ्च्यते। नाम अध्यारोप अपवादन्यायेन निष्प्रपञ्चस्यापि ब्रह्मणः विस्तारः आलोचनं सम्भवति। इदानीम् अस्मिन् पर्याये अस्मिन् आलोचन
विधौ अस्मिन् आलोचनविधौ आदौ अध्यारोपस्य आलोचनं भवति, ततः परम् अपवादस्य आलोचनं भवति। यतः अध्यारोपः सर्वैः अनुभूयते, इदानीं देहेन्द्रियादिभिः अभिन्नतया ब्रह्मणः सत्त्वं सर्वे अनुभवन्ति। कथं? ततः उपाधीनां निषेधं कृत्वा शुद्धब्रह्म शास्त्रेण ज्ञायते। अतः उच्यते सर्वप्रत्यय वेद्येऽस्मिन् ब्रह्मरूपे व्यवस्थिते प्रपञ्चस्य प्रविलयः शास्त्रेण प्रतिपाद्यते। इदानीं प्रपञ्चेन सह अभिन्नतया ब्रह्म सर्वैः ज्ञायते, परन्तु निष्प्रपञ्चरूपेण यदि ब्रह्मणः ज्ञानम् अपेक्षते तर्हि तत्र शास्त्रं किञ्च गुरूपदेशः श्रवणमनननिदिध्यासनानि एव उपायभूतानि भवन्ति। इदानीम् अध्यारोप अपवाद न्याये आदौ अध्यारोपः प्रतिपादनीयः, तदनन्तरं तस्य अपवादः कथ्यते। अयम् अध्यारोपः अध्यासः इति अनर्थान्तरं भवति, नाम पर्यायवाचकाः शब्दाः। अतः अध्यारोपापवाद न्याये आदौ एव अध्यारोपस्य कथनं भवति। अतः अध्यारोपस्य अध्यासस्य एव आलोचनम् आदौ विधेयम्। तर्हि वयम् इदानीं पश्यामः यत् अध्यासस्य कस्तावदर्थः, किञ्च अध्यासस्य किं लक्षणं, किं वा प्रमाणम्। इदानीम् अध्यासलक्षणविषये आलोचयामः। वयं जानीमहे यत् लक्षणप्रमाणाभ्यां वस्तुसिद्धिः न तु उद्देशमात्रेण, नाम लक्षणेन प्रमाणेन च वस्तुनः सिद्धिः भवति। आदौ एकस्य वस्तुनः लक्षणं विधीयते, तदनन्तरं तल्लक्षणं तस्मिन् लक्ष्यवस्तुनि अस्ति न वा इति विचारः विधीयते। एवं लक्षणद्वारा किञ्च लक्षणस्य लक्ष्ये स्थितिः अस्थितिः वा इति परीक्षाद्वारा वस्तुसिद्धिः भवति। एवम् उद्देशलक्षणपरीक्षामार्गः इति कथ्यते। तर्हि आदौ अध्यासस्य सिद्धये अध्यासस्य लक्षणम् अपेक्षितम्। लक्षणं नाम असाधारणः धर्मः, येन धर्मेण लक्ष्यवस्तु इतरेभ्यः पृथक्कृत्य ज्ञातुं शक्यते। तर्हि सदानन्दयोगीन्द्रेण एकः ग्रन्थः लिखितः, तस्य नाम अस्ति वेदान्तसारः। तस्मिन् वेदान्तसारे अध्यासस्य लक्षणम् एवमस्ति: असर्पभूतायां रज्जौ सर्पारोपवत् वस्तुनि अवस्त्वारोपः अध्यारोपः। तत्र उदाहरणमस्ति असर्पभूतायां रज्जौ सर्पारोपवत्, मूलं लक्षणं तु वस्तुनि अवस्त्वारोपः अध्यारोपः। इदानीं वस्तुनि किं नाम वस्तु? वस्तु नाम सच्चिदानन्दं ब्रह्म। एवं ब्रह्मणि अवस्तु किं नाम अवस्तु? ब्रह्म भिन्नं यदखिलमस्ति अविद्यादि सकल जडसमूहः सः भवति अवस्तु। एवं ब्रह्मणि वस्तुनि अविद्यादि सकल जडसमूहानां यः आरोपः भवति, आरोपः नाम भ्रामिकं यत् तादात्म्यं, सः आरोपः भवति अध्यारोपः। एवं यथा रज्जुः अस्ति, रज्ज्वां रज्जुभिन्नस्य अपरस्य एकस्य सर्पस्य तत्र आरोपः भवति। रज्जुः सर्पः नास्ति, रज्जुः असर्पभूता अस्ति। तस्याम् असर्पभूतायां रज्जौ यथा तत्र अविद्यमानस्य कस्यचित् कल्पितस्य सर्पस्य आरोपः विधीयते, तथैव वस्तुनि नाम ब्रह्मणि अविद्यादि सकल जडसमूहानां योऽयम् आरोपः, सः आरोपः भवति अध्यारोपः। एवम् अध्यारोपस्य लक्षणं विहितं, नाम परत्र परस्य आरोपः एकस्मिन् तत् इतरस्य आरोपः भवति अध्यारोपः। परन्तु एतल्लक्षणं यदि स्वीक्रियते तर्हि इतर दर्शनानि यानि सन्ति तेभ्यः दर्शनेभ्यः अद्वैतवेदान्तस्य यः अध्यासविचारः तस्य पार्थक्यं कर्तुं न शक्यते, व्यावृत्तिः न सम्भवति। अतः यतः परत्र परावभासः इति सर्वे अङ्गीकुर्वन्ति, यत् एकस्मिन् वस्तुनि अपरस्य कस्यचित् तत्र अविद्यमानस्य वस्तुनः आरोपः भवति इति सर्वे एव ख्यातिस्थले अध्यासस्थले अङ्गीकुर्वन्ति। अद्वैतवेदान्तस्य किं तावद् वैलक्षण्यम् इति शङ्कराचार्यकृतात् लक्षणात् ज्ञातुं शक्यते। शङ्कराचार्येण
ब्रह्मसूत्रस्य अध्यासभाष्ये अध्यासस्य लक्षणं विधीयते स्मृतिरूपः परत्र पूर्वदृष्टावभासः इति। स्मृतिरूपः परत्र पूर्वदृष्टावभासः इति। तत्र स्मृतिरूपः इति पदस्य कः अर्थः? स्मृतेः रूपम् इव रूपं यस्य सः। नाम स्मृतेः यत् स्वरूपं भवति, स्मृतेः यादृशं स्वरूपं भवति, तादृशं स्वरूपं यस्य अवभासस्य सः अवभासः भवति अध्यासः। किंच परत्र इति पदस्य कः अर्थः? परत्र नाम परस्मिन्, नाम स्वभिन्ने। पूर्वदृष्टपदस्य पूर्वदृष्टावभासः नाम पूर्वदृष्टस्य अवभासः, पूर्वदृष्टावभासः। पूर्वं यद् दृष्टं ज्ञातम् अथवा पूर्वं यद् ज्ञानं तस्य अवभासः भवति पूर्वदृष्टावभासः। अवभासः नाम भवति ज्ञानं, ज्ञेयः वा। तत्र अवपूर्वकात् भास् धातोः घञ् प्रत्यये अवभास शब्दस्य निष्पत्तिः भवति। अत्र घञ् प्रत्ययः भावेपि भवति, कर्मणि अपि भवति। अतः अवभासः इति पदं ज्ञान स्थले अपि नेतुं शक्यते, किञ्च ज्ञेयस्थले अपि नेतुं शक्यते। अतः वयं किं ज्ञातवन्तः? यत् पूर्वदृष्टस्य परत्र स्मृतिसदृशः यः अवभासः सः भवति अध्यासः। तर्हि इदानीं लक्षणसङ्गतिं कुर्मः। उदाहरणे इदानीं शुक्तौ रजतं भासते। एकः प्रचुरालोककारणात् शुक्तिं रजतत्वेन पश्यति, शुक्तिः इति न जानाति। इदानीं पूर्वं सः आपणे चाकचिक्ययुक्तं रजतं दृष्टवान्, अतः रजतं तस्य पूर्वदृष्टं भवति। इदानीं पूर्वदृष्टस्य नाम पूर्वदृष्टसदृशस्य नहि तस्यैव इह अवभासः, आपणे दृष्टं यद् रजतं तद् रजतसदृशस्य एकस्य रजतस्य इदानीं शुक्तौ अवभासः भवति। तर्हि पूर्वदृष्टस्य नाम पूर्वदृष्टसजातीयस्य परत्र नाम स्वभिन्ने शुक्तौ स्मृतिसदृशः यः अवभासः। स्मृतिसदृशः नाम स्मृतौ ये स्वभावाः वर्तन्ते, यथा असन्निहितविषयत्वम् अथवा कारणत्रितयजन्यत्वम्, एतद्विषये अग्रे आलोचनमस्ति। एवं स्मृतिसदृशः यः अवभासः पूर्वदृष्टस्य आपनादिदृष्टस्य आपनादिषु दृष्टं यद् रजतं तत्सदृशस्य परत्र नाम तद्भिन्ने शुक्त्यादौ स्मृतिसदृशः यः अवभासः सः भवति अध्यासः इति। अध्यासस्य लक्षणसङ्गतिः। इदानीं अध्यास पदार्थः कः इति अस्माभिः उच्यते। अधिपूर्वकात् क्षेपणार्थकात् अस् धातोः भावे कर्मणि वा घञ् प्रत्यये अध्यास शब्दः सिद्ध्यति। नाम अधि नाम उपरि, अधिशब्दस्य अर्थः भवति उपरि। असु क्षेपणे इति क्षेपणार्थकः भवति अस् धातुः। तर्हि अधिपूर्वकात् क्षेपणार्थकात् दिवादिगणीयात् अस् धातोः भावे कर्मणि वा घञ् प्रत्यये अध्यास शब्दस्य सिद्धिः भवति। तर्हि भावे यदा घञ् प्रत्ययः भवति तदा अध्यासपदस्य अर्थः भवति अध्यारोपणम्। यदा कर्मणि घञ् प्रत्ययः भवति तदा अध्यासपदस्य अर्थः भवति अध्यारोपितं वस्तु। तेन कः अर्थः आयाति? इदानीं रज्जौ भ्रमवशात् जायमानं यत् सर्पज्ञानं तदपि अध्यासपदवाच्यं। किञ्च रज्जौ अध्यारोपितः यः सर्पः सोऽपि अध्यासपदवाच्यः। ज्ञातं? यतः भावे कर्मणि च तत्र प्रत्ययः विहितः। यदा भावे घञ् प्रत्ययः भवति तदा अध्यासशब्दः भ्रमज्ञानं नाम आरोपं सूचयति। यदा च कर्मणि घञ् प्रत्ययः भवति तदा अध्यासशब्दः अध्यारोपितं वस्तु यदस्ति तत् सूचयति। अतः आद्यस्तावत् ज्ञानाध्यासः, द्वितीयस्तावत् अर्थाध्यासः। इदानीम् अध्यासपदस्य अर्थं वयं ज्ञातवन्तः। यत् अध्यासपदस्य अर्थः
अध्यारोपः, अध्यारोपणम्, आरोपः इति भवितुमर्हति, अथवा आरोपितं वस्तु, आरोपितः विषयः भवितुमर्हति इति वयं ज्ञातवन्तः। इदानीम् अध्यासस्य लक्षणम् अस्माभिः वीक्षितं, तस्य लक्षणस्य विचारः वाचस्पतिमिश्रेण भामती टीकायां किञ्च प्रकाशात्मयतिना विवरणे, नाम पञ्चपादिका विवरणे तस्य व्याख्यानं कीदृशं कृतम् इति वयं द्रष्टुमिच्छामः, पश्यामः। वाचस्पतिमिश्रः अध्यासलक्षणस्य विचारं कथं करोति? वाचस्पतिमिश्रस्य मते स्मृतिरूपत्वं नाम असन्निहितविषयत्वम्। इदानीं यदा स्मृतिः, इदानीं यदि अहं मातरं स्मरामि, तस्य तात्पर्यमिदं यत् माता, स्मरणे विषयः माता, माता मम समीपे नास्ति। इदानीम् अहं यदि मोदकस्य स्मरणं करोमि, यन्मोदकम् अहम् आपणे खादितवान्, तर्हि इदानीं यतः तत् स्मरामि, अतः मोदकं मम पुरतः नास्ति। अतः स्मृतेः यः विषयः भवति सः भवति असन्निहितविषयः, समीपे अनवस्थितः विषयः। यदा शुक्तौ रजतस्य आरोपः भवति, तदा रजतं नाम सत्यभूतं रजतं न हि पुरतः वर्तते। अतः स्मृतिरूपत्वं नाम असन्निहितविषयत्वं। तेन को लाभः इति चेत्, तेन प्रत्यभिज्ञायाम् अध्यासलक्षणस्य अतिव्याप्तिः न भवति। इदानीं परत्र परावभासः नाम परत्र पूर्वदृष्टावभासः इत्येव यदि लक्षणं, तर्हि प्रत्यभिज्ञायाम् अतिव्याप्तिः भवति। का नाम प्रत्यभिज्ञा? पूर्वदृष्टस्य कस्यचित् विषयस्य परस्मिन् काले तद्दर्शनेन पुनः तद्विषयकं यत् ज्ञानं, सा भवति प्रत्यभिज्ञा। उदाहरणं, यथा देवदत्तः कश्चित् जनः, सः देवदत्तः वाराणस्यां वसति। इदानीं सः दिल्लीम् आगतः। दिल्ल्याम् अहमस्मि। अहं दिल्ल्यां देवदत्तं दृष्ट्वा कथयामि, अरे सोऽयं देवदत्तः, नाम वाराणस्यां यं देवदत्तम् अहं दृष्टवान्, अयं स एव देवदत्तः। इदानीं तस्मिन् काले वाराणस्यां यः देवदत्तः वीक्षितः सः भिन्नः। कुतः भिन्नः? तत्र कालः भिन्नः, देशः भिन्नः। अतः तादृशविशेषणवान् यः देवदत्तः सोऽपि भिन्नः। इदानीं पुरतः भासते यः देवदत्तः, सः भिन्नः। सः इदानीं दिल्ल्यां वर्तते, सः इदानीं वर्तते। अतः विशेषणभूताः देशकालादयः इदानीं भिन्नाः। तथापि पूर्वदृष्टस्य तथा इदानीं भासमानस्य, इदानीं दृष्टस्य दृश्यमानस्य देवदत्तस्य अभेदः सूच्यते। अत्रापि किं भवति? परत्र नाम अस्मिन् देशे अस्मिन् काले विद्यमाने देवदत्ते पूर्वदृष्टस्य नाम वाराणस्यां तत्काले दृष्टस्य देवदत्तस्य ज्ञानं भवति। अतः यदि केवलं परत्र पूर्वदृष्टावभासः इति लक्षणं स्यात्, तर्हि प्रत्यभिज्ञायां लक्षणस्य अतिव्याप्तिः स्यात्। परन्तु यदि स्मृतिरूपत्वं लक्षणे योज्यते, तर्हि स्मृतिरूपत्वं किं सूचयति? असन्निहितविषयत्वं। प्रत्यभिज्ञायां विषयः सन्निहितः भवति। यतः प्रत्यभिज्ञायां विषयः सन्निहितः भवति, अतः स्मृतिरूपत्वम् इति यल्लक्षणविशेषणं तत् अत्र न गच्छति। तेन प्रत्यभिज्ञायां न अतिव्याप्ति। अतः स्मृतिरूपः परत्र पूर्वदृष्टावभासः इति निर्दुष्टं लक्षणं भवति। परत्र इति पदस्य कः अर्थः तेन विहितः? परत्र नाम स्वभिन्ने। अत्र स्वभिन्ने नाम अत्र अधिष्ठाने। रजतस्य परत्र नाम स्वभिन्ने शुक्तौ, शुक्तौ अधिष्ठाने इति तात्पर्यम्। अधिष्ठानं नाम किं? यत्र आरोपः भवति तद्भवति अधिष्ठानं। ज्ञातम्? एवं शुक्तौ रजतस्य आरोपः भवति चेत् शुक्तिः अधिष्ठानं। ब्रह्मणि जगतः आरोपः भवति चेत् ब्रह्म अधिष्ठानं। पूर्वदृष्टस्य अवभासः इत्यत्र पूर्वदृष्टस्य इति पदस्य अर्थः तेन कृतः पूर्वज्ञातस्य इति। तेन च आरोप्यस्य मिथ्याभूतत्वं सूचितं। नाम
पूर्वदृष्टस्य इदानीम् अवभासः, अतः इदानीं सः विषयः नास्ति, अतः इदानीं सः विषयः मिथ्याभूतः। एवं पूर्वदृष्टस्य इति पदेन इदानीम् आरोपणीयः सूचितः भवति, तस्य च मिथ्याभूतत्वं सूचितं भवति। अवभासः इति पदस्य विचारप्रसङ्गे वाचस्पतिमिश्रेण तत्र प्रावीण्यं प्रदर्शितं। तेन उच्यते अवभासः नाम ज्ञानम्। इदानीम् अवभासः नाम तत्र उच्यते भासः इति पदस्य अर्थः एव भवति ज्ञानं। भासः नाम ज्ञानं। तर्हि अवभासः इति पदस्य कः अर्थः उच्यते अवसन्नः, अवमतो वा भासः अवभासः। अवसन्नः भासः नाम इदानीं शुक्तौ रजतं भासते। यदा भवान् शुक्तिं पश्यति तदा रजतज्ञानं नश्यति, अतः तदा रजतज्ञानस्य अवसादः जातः, उच्छेदः जातः। एवं यस्य भासस्य उच्छेदः भवति सः भासः भवति अवभासः। इदानीं केषुचित् स्थलेषु तावत् एवं प्रकारेण उच्छेदः न भवति। यथा मृगतृष्णिकायां यदि जलं कश्चित् पश्यति सः आदौ धावति जलं पिबामि इति। मृगतृष्णा समीपं गत्वा स जलं न प्राप्नोति, स जानाति अयं केवलं बालुका राशिः एव, सूर्यालोककारणात् जलवद् भाति, परन्तु तथापि सः दूरे जलं पश्यति। तर्हि तत्र जलभासस्य जलज्ञानस्य उच्छेदः न जातः, परन्तु किं जातम्? अवमानः जातः। अवमानः नाम यौक्तिकतिरस्कारः। अयं च तिरस्कारः जातः इति कथं वक्तुं शक्यते? यतः तद्विषयकः व्यवहारः पुनः न सम्भवति। यथा भवन्तः पश्यन्तु, इदानीमपि तत्र मरीचिका दृश्यते, जलं दृश्यते, परन्तु भवान् न धावति, तज्जल आदानाय भवतः प्रवृत्तिः न भवति, यतः भवान् जानाति यत् तत्र जलं नास्ति, यद्यपि तत्र जलं भासते। अतः अवसन्नः, अवमतो वा भासः, अवभासः इति उभयथापि वाचस्पतिमिश्रेण व्याख्यानं कृतम्। अतः लक्षणसमन्वयः कथं भवति? अतः पूर्वदृष्टस्य नाम पूर्वज्ञातस्य परत्र नाम तद्भिन्ने सद्वस्तुनि यः अवभासः नाम बाधितं तिरस्कृतं वा यज्ज्ञानं सः भवति अध्यासः। एवं प्रकारेण लक्षणसङ्गतिः लक्षणम् एवं प्रकारेण आलोचयितुं शक्यते। वाचस्पतिमिश्रमते तावत् अवभासः इत्येव अध्यासस्य संक्षिप्तं लक्षणम्। अवभासः इत्येव लक्षणं। तर्हि पूर्वदृष्टादिकं किमर्थम् उच्यते? दृष्ट इत्यादिकं यदुक्तं तद् लक्षणस्य परिष्कारार्थं लक्षणस्य सुखबोधार्थम् इत्येव मन्तव्यम्। यतम् एवं वाचस्पतिमिश्रेण अध्यासस्य व्याख्यानम्, अध्यासलक्षणस्य व्याख्यानं विहितम्। इदानीं वयं पश्यामः प्रकाशात्मयतिः कथम् अध्यासलक्षणस्य व्याख्यानं विदधाति। तेषां मते स्मृतिरूपत्वं नाम कारणत्रितयजन्यत्वं। यथा स्मृतिः कारणत्रितयजन्या, तथैव अध्यासः अपि कारणत्रितयजन्यः, नाम त्रिभिः कारणैः उत्पद्यते। तत्र कारणरूपेण त्रीणि वर्तन्ते। किं तावत् तत् कारणत्रयम् इति चेदुच्यते दोषः, संस्कारः, संप्रयोगश्च। इदानीं यदा शुक्तौ रजतं वयं पश्यामः तदा वस्तुगत्या तत्र रजतं नास्ति, पूर्वं रजतं दृष्टम् इति कालव्यवधानम्, अमनोयोगः सम्यक् रूपेण न दृष्टम्, एवं प्रकारेण दृष्टं पुनः न दृष्टम्, एवम् अमनोयोगकारणात् तथा प्रतीतिः भवति। एवं कालव्यवधानम्, अमनोयोगः इत्यादयः भ्रमस्थले दोषाः भवन्ति। किञ्च भ्रमस्थले के संस्काररूपेण किमस्ति? इदानीं रजतं मया पूर्वं दृष्टम्, अतः पूर्वज्ञानजन्यः रजतसंस्कारः मम बुद्धौ वर्तते, अतः सः संस्कारः अपि तत्र कारणरूपेण वर्तते। किञ्च संप्रयोगः, तत्र इन्द्रियसुप्त्या सह यः इन्द्रियसन्निकर्षः, एवं त्रिविधं तत्र वर्तते, दोषः, संस्कारः, संप्रयोगश्च। स्मृतिरूपत्वं नाम एतत् कारणत्रितयजन्यत्वम्। परत्रपदस्य कः अर्थः?
परत्र नाम स्वभिन्ने अधिष्ठाने। पूर्वदृष्टपदस्य अर्थस्तावदत्र कृतं विवरणकारेण पूर्वदृष्टसजातीयमिति। यतः पूर्वं यद् रजतं दृष्टं तदेव अत्र भासते इति न, अत्र तत् सदृशं रजतं भासते। इदानीं शुक्तौ यद् रजतं भासते तत् अभिनवं, तत् कालोत्पन्नं, किञ्च अनिर्वचनीयम्। एतत् पूर्वमासीत् इति न, यदा पश्यति तदैव अस्ति, यदा न पश्यति तदा नास्ति। यतः इदम् अभिनवं तत्कालोत्पन्नं, किञ्च सदसद्भ्याम् अनिर्वचनीयम्। अवभासपदस्य अर्थः तेन ज्ञानम् इत्येव कृतम्। अवभासो नाम ज्ञानं, ज्ञानविषयो वा, यतः तत्र भावे कर्मणि वा घञ् प्रत्ययः भवितुमर्हति। इदानीं परत्र लक्षणस्य अर्थः कः आगच्छति? परत्र नाम अन्यत्र, पूर्वदृष्टसजातीयस्य अन्यस्य कारणत्रितयजन्यः नाम एतत् दोषसंस्कारसंक्रयोगजन्यः यः अवभासः, यत् ज्ञानं, सः अध्यासः इति अर्थः आगच्छति। प्रकाशात्मा यतिस्तावत् कथयति परत्र परावभासः इति अध्यासस्य संक्षिप्तं लक्षणं भवितुमर्हति। तथापि पूर्वदृष्टादयः तु तस्य लक्षणस्य विस्तारार्थं, किञ्च इतर व्यावृत्त्यर्थम्। अध्यासस्य बहुधा भेदाः कल्पयितुं शक्यते। यथा आदावेव अध्यासस्य यः भेदः सः भवति अर्थाध्यासः, ज्ञानाध्यासश्च। इदानीं शुक्तौ रजतं भासते। शुक्तौ यदा रजतस्य आरोपः, यदा तत्र भ्रमभूतः पदार्थः बोध्यते तदा अर्थाध्यासः भवति। यदा च शुक्तौ रजतज्ञानस्य अध्यासः तदा भवति ज्ञानाध्यासः। तर्हि अर्थाध्यासः नाम यदा रजतस्य अध्यासः तदा अर्थाध्यासः, यदा रजतज्ञानस्य अध्यासः तदा ज्ञानाध्यासः। इदानीं कदा अर्थाध्यासः कदा च ज्ञानाध्यासः अस्माकं भवति इति चेत् विवक्षानुसारम् एवं प्रकारेण तद् युगपद् भवति। अस्माभिः यद् वक्तुम् इष्यते तेनैव प्रकारेण वक्तुं शक्यते। तत् एवं इदानीं मम अर्थाध्यासः जातः, किञ्चित् कालात् परं ज्ञानाध्यासः भवति एवं नास्ति। तद् विवक्षाधीनं कथनसमये भिन्नेन भिन्नेन प्रकारेण कथ्यते। योऽयम् अर्थाध्यासः सः त्रिविधः: धर्मी अध्यासः, धर्माध्यासः, सम्बन्धाध्यासश्चेति। धर्मी अध्यासः नाम यदा रज्ज्वां सर्पस्य आरोपः भवति सः भवति धर्मी अध्यासः। नाम धर्मविशिष्टस्य धर्मिणः अपरस्मिन् धर्मिणि यः अध्यासः सः भवति धर्मी अध्यासः। एवं धर्मविशिष्टस्य सर्पस्य रज्ज्वां यः आरोपः, रज्ज्वां यः अध्यासः सः भवति धर्मी अध्यासः। इदानीं सर्पे विषयुक्तता अस्ति। सर्पस्य यः धर्मः तस्य धर्मस्य अपरस्मिन् धर्मिणि रज्ज्वां यः आरोपः सः भवति धर्माध्यासः। तर्हि धर्माध्यासः नाम कः? धर्मिस्थितस्य धर्मिणः अध्यासः न, धर्मिस्थितस्य धर्मस्य अपरस्मिन् धर्मिणि आरोपः। यथा आत्मनि चैतन्यं वर्तते ज्ञातम्, अथवा शरीरे लघुत्वं स्थूलत्वं शरीरे वर्तते, परन्तु तस्य आत्मनि, तस्य धर्मस्य आत्मनि आरोपः भवति। अतः जीवः कथयति अहं लघुः, अहं स्थूलः, धर्माध्यासः। सम्बन्धाध्यासः कः इति चेत् उच्यते यदा धर्मी अध्यासः धर्माध्यासश्च नास्ति, केवलं संसर्गस्य आरोपः, केवलं सम्बन्धस्य आरोपः भवति, तत्र भवति सम्बन्धाध्यासः। यथा उदाहरणम्, इदानीम् अहं पुस्तकमिति अहं न कथयामि, अहं जानामि अहं भिन्नः पुस्तकं भिन्नम् इति मया सम्यग् रूपेण ज्ञायते,
परन्तु अहं किं कथयामि, मम पुस्तकमिति। वस्तुगत्या पुस्तकेन सह मम सम्बन्धः नास्ति। आत्मा नित्य शुद्ध बुद्धमुक्त स्वभावः, केनचित् सह तस्य सम्बन्धः न वक्तुं शक्यते, पारमार्थिकः सम्बन्धः। तर्हि पुस्तकेन सह ब्रह्मणः यः सम्बन्धारोपः, यः सम्बन्धस्य अध्यारोपः, सः भवति सम्बन्धाध्यासः। नाम केवलमत्र सम्बन्धस्य आरोपः भवति। एवं प्रकारेण अर्थाध्यासः, धर्मीयाध्यासः, धर्माध्यासः, सम्बन्धाध्यासः इति त्रिविधः। अपरयापि दृष्ट्या अध्यासस्य द्वैविध्यं प्रतिपादयितुं शक्यते। सः भवति तादात्म्याध्यासः, संसर्गाध्यासश्च। तादात्म्याध्यासस्यैव अपरं नाम भवति स्वरूपाध्यासः। इदानीं यदा शुक्तौ रजतस्य आरोपः, सः भवति तादात्म्याध्यासः, तदा किं भवति, द्वयोः एकत्वं बुध्यते। नाम अधिष्ठानस्य किञ्च आरोप्यस्य अभेदः अस्मिन् अध्यासे ज्ञायते। यदा मनसि आत्मनः, अंतःकरणे आत्मनः यः अध्यासः, सः भवति संसर्गाध्यासः। अतः कथयामः अहं चिन्तयामि इति, अहं संकल्पयामि इति। परन्तु यदा केवलं यदा अभेद बुद्धि, नाम अधिष्ठानेन सह आरोप्यस्य अभेदः न सूचितः भवति, केवलं संसर्गः सूचितः भवति, तदा भवति संसर्गाध्यासः। यथा मम पुत्रः इति, अहं पुत्रः इति कश्चित् न कथयति, मम पुत्रः इति। तर्हि पुत्रेण सह संसर्गस्य केवलम् आरोपः तत्र विधीयते। एवं तादात्म्याध्यासः, संसर्गाध्यासः इति अध्यासद्वैविध्यं भवति। अपरयापि दृष्ट्या अध्यासस्य भेदः कल्पयितुं शक्यते। सः भवति सोपाधिकः अध्यासः, निरुपाधिकः अध्यासश्चेति। यत्र यत्र अध्यासे उपाधिः वर्तते, सः भवति सोपाधिकः अध्यासः। यत्र यत्र अध्यासे उपाधिः न वर्तते, सः भवति निरुपाधिकः अध्यासः। यत्र अधिष्ठान दर्शनेन एव आरोप्यस्य ज्ञानं निवर्तते, आरोप्यस्य निवृत्तिः भवति, तत्र भवति निरुपाधिकः अध्यासः। यत्र अधिष्ठान ज्ञाने सत्यपि उपाधिकारणात् आरोप्यस्य ज्ञानम् अथवा आरोप्यस्य नाशः न भवति, तत्र भवति सोपाधिकः अध्यासः। यथा उदाहरणं, यथा द्विचन्द्र, एवं अंगुली चक्षुषी अंगुली प्रदानं क्रियते चेत् चन्द्रद्वयं दृश्यते, उच्यते द्वितीयः चन्द्रः इति। यद्यपि वयं जानीमहे यत् एकः एव चन्द्रः इति, तथापि द्वितीयः चन्द्रः, द्वितीयस्य चन्द्रस्य अध्यासः भवति। यावत्कालपर्यन्तम् अङ्गुलिव्यापारः रूपः उपाधिः नैव अपाक्रियते, तावत्कालपर्यन्तम् अयम् अध्यासः स्थास्यति। अतः अयं सोपाधिकः अध्यासः। शुक्तौ रजतस्य यः अध्यासः अथवा रज्ज्वां सर्पस्य यः अध्यासः, सः अध्यासः भवति निरुपाधिकः अध्यासः। तत्र उपाधिः नास्ति, अतः अधिष्ठानज्ञानेन आरोप्यस्य निवृत्तिः भवति। एवं सोपाधिक निरुपाधिक भेदेन अध्यासः द्विविधः। किञ्च अध्यासस्य सादित्वेन अनादित्वेनापि द्वैविध्यं कल्पयितुं शक्यते। उदाहरणम्, अविद्या ब्रह्मणि आरोपिता, नाम ब्रह्मणि अविद्यायाः अध्यासः अस्ति। अयं च अध्यासः अनादिः भवति। अद्वैत वेदान्ते अनादि षट्कम् अङ्गीक्रियते। जीव ईशो विशुद्धासि तथा जीवेशयोर्विद अविद्या तच्चितोर्योगः षडस्माकम् अनादयः इति। तत्र अविद्या अनादि, किञ्च अविद्यया सह ब्रह्मणः यः सम्बन्धः सोऽपि अनादिः, नाम अयं यः अध्यासः सोऽपि अनादि। अतः अयं भवति अनादि अध्यासः। इदानीं शुक्तो रजतस्य यः अध्यासः अथवा रज्ज्वां सर्पस्य यः अध्यासः, सः अध्यासः भवति सादिः। अयं भवति सादिः अध्यासः। गतम्। एवं प्रकारेण अध्यासस्य बहुधा भेदाः कल्पयितुं शक्यन्ते। अध्यासः अस्ति, अध्यासः लक्षणेन सूचितः, परन्तु अध्यासः अस्ति अस्मिन् विषये किं प्रमाणम्? अत्र उच्यते, अत्र
लोकव्यवहारः एव प्रमाणं, न केवलं लोकव्यवहारः, शास्त्रीयव्यवहारः अपि अत्र प्रमाणम्। लौकिकव्यवहारः अध्यासपुरस्सरमेव प्रवर्तते, शास्त्रीयोऽपि व्यवहारः अध्यासपुरस्सरमेव प्रवर्तते। अतः अध्यासः अस्ति, अत्र नास्ति संशयलेशः। ननु कथं लौकिकाः सर्वे प्रमाणप्रमेयव्यवहाराः कथम् अध्यासपूर्वकं भवन्ति इति प्रतिपादनीयं भवति, प्रतिपादयामः। इदानीं शुद्धस्य ब्रह्मणः नैव व्यवहारः सम्भवति, न तस्य कार्यं करणं च विद्यते। बहुधा उक्तं तस्य निर्व्यापारत्वम् उक्तं, तस्य साक्षी चेता केवलो निर्गुणश्च इति तस्य साक्षित्वम् उक्तम्। तर्हि कदा अयं शुद्ध ब्रह्म प्रमाता भवति, प्रमात्री भवति? उच्यते देहेन्द्रियादिषु यदा अहं मम इति अभिमानं जायते तदा चैतन्यं प्रमाता भवति। यदा देहेन सह इन्द्रियेण सह तस्य तादात्म्य अध्यासः अथवा संसर्गाध्यासः भवति तदा एव चैतन्यस्य प्रमातृत्वं। तदा एवं अध्यासकारणात् आगतः यः प्रमाता, सः प्रमाता शरीरम् अधिष्ठाय इन्द्रियाणि व्यापारयन्ति। शरीरे स्थितः सन् इन्द्रियाणि व्यापारयन्ति, नाम विविध व्यापारेषु एतान् प्रचोदयन्ति। ततः परं ज्ञानम् उत्पद्यते, ज्ञानपूर्वकश्च व्यवहारः भवति। ज्ञानं नास्ति चेत् व्यवहारः न भवति। यदि घटं न जानीमहे तर्हि घटविषयकव्यवहारः अपि न सम्भवति। अतः पश्यामः यत् देहेन्द्रियादिषु अध्यासकारणात् यः अहं ममाभिमानः, सः अध्यास एव ज्ञानं, तादृश प्रमातृत्वं प्रति कारणं, प्रमातृत्वं ज्ञानं प्रति कारणं, प्रमातृत्वं तावत् इन्द्रियव्यापारं प्रति कारणं, इन्द्रियव्यापारः ज्ञानं प्रति कारणं, ज्ञानं व्यवहारं प्रति कारणम्। एवं प्रकारेण अध्यासपूर्वकमेव ज्ञानं व्यवहारः प्रवर्तते इति वक्तुं शक्यते। अतः प्रमातृत्वम् अध्यासात् सिद्ध्यति, प्रमातृत्वे सत्येव प्रमाणप्रमेयव्यवहारः सम्भवति। एवं ये प्राकृताः जनाः ते यथा एवं प्रकारेण व्यवहारं कुर्वन्ति, ये ज्ञानिनः विद्वांसः तेपि कुर्वन्ति। यथा उदाहरणं स्वीकुर्वन्तु भवन्तः। उदाहरणेन एव अस्य स्पष्टरूपेण बोधः भवितुमर्हति। इदानीं पशवः सन्ति। यदि भवान् हरिततृणं, ग्रीन् ग्रास्, हरिततृणं यदि हस्ते स्वीकृत्य तेषां समीपं गच्छति तर्हि पशवः लाङ्गूलं तत्र चालयित्वा आगच्छन्ति, तत् खादन्ति। किन्तु यदि कश्चित् दण्डं धृत्वा गच्छति तर्हि पलायते। तर्हि तेषां योऽयं प्रमाणप्रमेयव्यवहारः स च शरीरे अध्यासं सूचयति, नाम अयं मां ताडयिष्यति, मम शरीरे व्यथा भविष्यति इति तस्य पूर्वानुभवः अस्ति, अतः स पलायते। अहं शरीरं न इति बोधः तस्य नास्ति। एवं यथा लोके अपि यदि कश्चित् बहु उपहारं स्वीकृत्य आगच्छति, वयं तं प्रति गच्छामः, स्वीकुर्मः उपहारं। कश्चित् यदि भुषुण्डिकाम् आदाय आगच्छति अथवा तरवारीं नाम करवालम् आधारीकृत्य स्वीकृत्य आगच्छति तर्हि वयं ततः नाम ततः वयं निष्क्रान्ताः भवेम। एवं यथा साधारणाः जनाः तथैव विद्वांसः अपि तथैव कुर्वन्ति। अतः सर्वेषां व्यवहारः अध्यासपूर्वकः। ननु अस्तु, नाम लौकिकाः व्यवहाराः अध्यासपूर्वकाः। भवता उक्तं किल शास्त्रीयाः अपि सर्वेपि व्यवहाराः अध्यासपूर्वकाः इति। तत् कथं वक्तुं शक्यते? शास्त्रं किल प्रकृतं तत्त्वम् उपस्थापयति। अतः शास्त्रं कथं तथा अध्यासपूर्वकं भवेत्? अत्र उच्यते यत् शास्त्रे ये विधयः प्रोक्ताः सर्वेपि विधयः अध्यासपूर्वकम् एव प्रोक्ताः। नो चेत् विधीनां प्रसङ्गः एव नास्ति। शुद्ध ब्रह्मणि न हि विधिः सम्भवति। कस्य कृते विधिः स्यात्?
यदि जीवत्वं न सिद्ध्येत्, अध्यासकारणात् जीवत्वं न सिद्ध्येत्, तर्हि विधीकं प्रति स्यात्। अतः अध्यासपूर्वकमेव अखिलं भवति। अतः शास्त्राणि अपि आत्मनि वर्णः, आश्रमः, वयः, अवस्था इत्यादि विशेषम् अध्यस्य एव प्रवर्तते। शास्त्राणि अपि तथैव प्रवर्तन्ते। यथा उदाहरणं वर्णविषये। वर्णविषये किम् उच्यते? वर्णविषये उच्यते राजा राजसूयेन यजेत। इदानीं राजा कः भवति? क्षत्रियः राजा भवति। तर्हि अत्र आत्मनि क्षत्रियत्वस्य आरोपपुरस्सरमेव एषः विधिः प्रवर्तते। अतः वर्णाध्यासपुरस्सरम् एव एष विधिः अस्ति। आश्रमाध्यासस्य उदाहरणं तावत् गृहस्थः सदृशीं भार्यां विन्दे। गृहस्थः गृहस्थाश्रमी यः भवति सः भार्यां स्वीकरोति। अतः अत्र आत्मनि गृहस्थत्वस्य आरोपः भवति। तादृश आरोपपूर्वकम् एव अत्र व्यवहारः प्रवर्तते। वयोध्यासपूर्वकमपि विधिः अस्ति। यथा 8 वर्षं बालकम् उपनयीत, तम् अध्यापयीत। तर्हि बालके तत्र आत्मनि 8 वर्षत्वस्य आरोपः तत्र विहितः। तेन एव तत्र विधिः प्रवर्तते। तत्रापि अध्यासपूर्वकम् एव विधेः प्रवृत्तिः अस्ति। अवस्थाध्यासः अपि अस्ति। यथा अप्रतिसमाधेय व्याधीनां जलादिप्रवेशेन प्राणत्यागः इति उच्यते। इदानीम् एषा जीवस्य काचित् अवस्था, यदा व्याधयः भवन्ति, येषां प्रतिसमाधानं कर्तुं न शक्यते, येषां व्याधीनाम् औषधं नास्ति, तदा किं कर्तुं शक्यते? तदा जलप्रवेशेन प्राणत्यागः कर्तुं शक्यते इति विधिः अस्ति। इदानीं स विधिः कस्य कृते? यः तादृश अवस्थायाम् अस्ति तस्य कृते। तर्हि आत्मनि तादृश अवस्थायाः आरोपं कृत्वा एव अयं विधिः प्रवर्तते। न हि एतेषु विधिषु क्वचिदपि नित्य शुद्ध बुद्ध मुक्त आनंद स्वभावस्य ब्रह्मणः उल्लेखः विधीयते। यतः शुद्धं ब्रह्म अकर्तृ अस्ति। अतः यदि शुद्ध ब्रह्म विषये उच्यते न हि तत्र कश्चिदपि विधिः प्रवर्तते। अतः एवं सर्वेपि लौकिकाः वैदिकाः सर्वेपि ये व्यवहाराः सन्ति, सर्वेपि व्यवहाराः अध्यासपूर्वकाः भवन्ति। तर्हि इदानीं वयं ज्ञातवन्तः यत् अध्यासः नाम कश्चित् वर्तते। अध्यासस्य किं तावत् लक्षणं, किञ्च अध्यासे किं तावत् प्रमाणमिति। यद्यपि प्राथमिकदृष्ट्या यदि दृश्यते तर्हि बोद्धुं शक्यते न हि ब्रह्मणि तदितरस्य ब्रह्मणि नाम आत्मनि अनात्मनः अध्यासः कदाचिदपि न सम्भवति इति प्रथमतः प्रतीतिः भवति। यथा उभयोः अत्यन्तं भेदः। इदानीं यदि सादृश्यं नास्ति तर्हि अध्यासः प्रायशः न भवति। इदानीं सर्षपे नाम तत्र मास्टर्ड् सीड्स्, सर्षपे न हि पर्वतस्य भ्रमः कश्चित् भवति। सर्षपं दृष्ट्वा अरे पश्य अयं पर्वतः इति न हि कश्चित् कथयति। न हि सर्षपस्य पर्वतस्य च किञ्चित् सादृश्यमस्ति। तथा आत्मा नित्यः भवति, आत्मा विषयी भवति, आत्मा चेतनः भवति, अनात्मा जडः भवति, अनात्मा असर्वज्ञः भवति, अनात्मा विषयः भवति। एवं बहुभेदः अनयोः वर्तते। तथापि यद्यपि अनयोः महान् भेदः, आत्मानात्मनोः महान् भेदः, तथापि लोके अहं मम इति नैसर्गिकः व्यवहारः दृश्यते। अतः युक्तितः असिद्धोपि अयम् अध्यासः लोके अस्ति इति अङ्गीकरणीयम् एव। इदानीं यतः अध्यासः अस्ति, यतः अध्यासः एवं स्वरूपः वर्तते, यतः अध्यासकारणात् सर्वाः अनर्थाः सिद्ध्यन्ति, सर्वेषाम् अनर्थानां कारणम् अयम् अध्यासः। अतः अस्य अध्यासस्य निवृत्तये यत्नः विधेयः। इदानीं यदि अध्यासकारणात् यदि कापि क्षतिः नास्ति तदा तस्य अध्यासस्य निवारणाय अस्माकम् उद्योगः न भवति।
इदानीं सुप्तो भवान् रजतं दृष्टवान्, तेन कश्चिदपि दोषः नास्ति, अतः तस्य भ्रमस्य निराकरणाय कदाचित् प्रवृत्तिः न स्यात्। परन्तु ब्रह्मणि देहेन्द्रिय मनोबुद्ध्यादीनाम् अध्यासकारणात् कर्तृत्व भोक्तृत्वादिकं यत् समापन्नं तादृश कर्तृत्व भोक्तृत्व कारणात् अस्ति। दुःखस्य निवारणं यतः भवेत् तदर्थम् अध्यासस्य निवारणम् अपेक्षते। अतः सर्वेषाम् अनर्थानां योऽयं हेतुः अध्यासः, तस्य अध्यासस्य निवृत्तये किञ्च जीव ब्रह्मैक्यानुभूतिसिद्धये ब्रह्मविचारः सुतरां कर्तव्यः। तस्मादेव ब्रह्मसूत्राणां व्याख्यानात् पूर्वमेव शंकराचार्येण अध्यासभाष्यस्य ग्रथनं कृतम्। अथातो ब्रह्मजिज्ञासा इति सूत्रस्य भाष्यम् आदौ न कृतम्। इति सूत्रस्य भाष्य सम्बद्धः यः अध्यासः, तस्य अध्यासस्य एव आलोचनम् आदौ श्रीमता भगवता शंकराचार्येण विहितम्। नियमः अस्ति यस्य निवृत्तिः अपेक्षते, यस्य बाधनं विधेयं, यस्य निषेधः इष्टः, तस्य स्वरूपं यदि ज्ञायते तर्हि तस्य निषेधः कर्तुं शक्यते। इदानीं यः शत्रुः मम समीपे अस्ति, यदि शत्रोः स्वरूपं वयं न जानीमहे, शत्रोः समीपे कीदृशानि अस्त्राणि सन्ति इति यदि वयं ज्ञातुं न शक्नुमः, तर्हि तस्य वारणं कथं कर्तुं शक्यते? तर्हि अतः किं करणीयं भवति? अतः आदौ निवर्त्यं यदस्ति, शत्रुः यः पुरतः वर्तते, तस्य विषये सम्यक् रूपेण बुद्धिः आधेया, तस्मिन् विषये तस्य स्वरूपविषये स्पष्टः विचारः यथा तिष्ठेत्, तदर्थमेव अध्यासस्य आलोचनम् आदौ सन्निहितम्। एवं अध्यासस्वरूपज्ञानेन तस्य निवृत्तये यत्नो विधातुं शक्यते इति अद्वैत वेदांत ग्रंथेषु अध्यासः महता यत्नेन आलोच्यते। एवं अस्मिन् वर्गे अध्यासस्य स्वरूपविषये, अध्यासस्य लक्षणविषये, प्रमाणविषये, लोके अध्यासस्य वर्तमानताविषये अस्माभिः बहुधा आलोचितम्। धन्यवादाः सर्वेभ्यः, सर्वे सावधानं श्रुतवन्तः इति इत्युक्त्वा पुनः सर्वेभ्यः मम नमस्कारान् विनिवेद्य अत्रैव वाग्व्यापारात् विरमामि। नमस्ते। Thank you, sir. Thank you very much. Welcome.